मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः दीर्घदर्शनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अदोक्षिताय नमः नरसिंहाय वक्षिताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः तिष्ठन्तो भगवद्गीताचार्याः ये च बालकाः ये च श्यामविरोधेन ब्रह्मक्रमसमारभे ॐ भोः ॐ भुवः ॐ शुभः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ आपो ज्योतिरसि ब्रह्म भूर्भुवस्सुवः भगवताग्नेय भगवत्रे चरणसुभे सवने द्वितीयमुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरुदक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकशान्तमानः श्रीजगन्नाथसंवत्सरे शुभपक्षे शुभऋतौ शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषणविशिष्टायां स्यां शुभऋतुर्गणस्य गोत्रशान्तिस्य गोपालाचरणस्य सत्यवतीनन्दस्य यामिनीनन्दस्य दामिनीनन्दब्रह्मणगौरवसूत्रस्य परिरामाचरणस्य लक्ष्मीनरसिंहानन्द रघुब्रह्मण गौरवसूत्रस्य कृष्णमाचरणस्य सूर्यमणिनन्दस्य ऐश्वर्यानन्दस्य हेमन्त रघुब्रह्मण ब्रह्मसूत्रस्य अमरदीपनन्दस्य कल्याणनन्दस्य अक्षतलक्ष्मीनन्दस्य कृतिकानन्दस्य रघुब्रह्मण सनातनगोत्रस्य अशोकचार्यनन्दस्य लक्ष्मीबाईनन्दस्य संतोषकुमारनन्दस्य नवज्योतिनन्दस्य कार्तिकेयानन्दस्य भानुप्रियानन्दस्य स्वातिनन्दस्य सहकुटुम्बानाम् उपनयनगोत्रस्य अशोकचार्यनन्दस्य रूपालीनन्दस्य कौशिकनन्दस्य तुरल्यनन्दस्य सहकुटुम्बानाम् सुवर्णगोत्रस्य इन्द्रमूर्तिनन्दस्य वैशालीनन्दस्य सहकुटुम्बानाम् पारपरगोत्रस्य वेङ्कटरमणनन्दस्य श्रीदेवीनन्दस्य साईमनस्वीनन्दस्य साईमनोजनन्दस्य सहकुटुम्बानाम् शरदालगोत्रस्य नारायणनन्दस्य अन्नपूर्णानन्दस्य रामशरणन्दस्य कृष्णदयानन्दस्य सहकुटुम्बानां पालगोत्रस्य कृष्णारेड्डन्दस्य उमानन्दस्य साईप्रथमरेड्डन्दस्य सहकुटुम्बानां निरुगोत्रस्य शरच्चन्द्रारेड्डन्दस्य सुप्रियानन्दस्य विवेकानन्दस्य भगवान् रेड्डन्दस्य शोभानन्दस्य सहकुटुम्बानां कर्तुनागोत्रस्य हर्षवर्धन रेड्डन्दस्य मनीषानन्दस्य नरसिंहरेड्डन्दस्य इंदुमतीनन्दस्य सहकुटुम्बानां साङ्ख्यानन्दस्य श्रीशरणनन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य अनूषानन्दस्य पर्णिकानन्दस्य क्रीडानन्दस्य स्रवन्तीनन्दस्य सहस्रनन्दस्य सहकुटुम्बानां कृष्णगोत्रस्य मुकेश जयसिंहनन्दस्य सौर्यनन्दस्य विकासनन्दस्य अभिषेकनन्द सहकुटुम्बानां तिरुगोत्रस्य महिवालरेड्डन्दस्य मंजुरानन्दस्य यशवन्तरेड्डन्दस्य कवितानन्दस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचारिणन्दस्य सुजातानन्दस्य कृष्णानन्दस्य भाग्यविकटनं सहकुटुम्बानां दामल्यवन्दस्य वेङ्कटरमणनन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां अपूर्णस्य गोत्रस्य ऋषिकृष्णनन्दस्य नवदानन्दस्य सहकुटुम्बानां वैद्युतमहाचोत्रस्य विजयकुमारनन्दस्य कल्याणनन्दस्य कृष्णवालिकानन्दस्य युवनसूर्यानन्दस्य सहकुटुम्बानां विभूषितगोत्रस्य विकासनन्दस्य पावनिनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानन्द सहकुटुम्बानां नक्षत्रगोत्रस्य बालशङ्करनायुडुनन्दस्य अनितानायुडुनन्दस्य रवि आनन्दनन्दस्य अनीशानन्दस्य सहकुटुम्बानां विगुलपालगोत्रस्य मल्लेशनन्दस्य नागमणिनन्दस्य परमेश्वरनन्दस्य साहित्यानन्दस्य माधवानन्द सहकुटुम्बानां विगुलगोत्रस्य
नागवेङ्कटसन्दीपनन्दस्य मौलिकानन्दस्य ज्ञानजतिन्दानन्दस्य वेङ्कटरमणन्दस्य श्यामलनन्दस्य कुटुम्बानं शनरुद्रस्य चनकुलभद्रस्य नरेशनन्दस्य नागराजनन्दस्य मनेश्वरनन्दस्य सात्विकनन्दस्य मन्मथनन्दस्य अनयमानन्दः कुटुम्बानं ऐडपालभद्रस्य बाबरानन्दस्य शिवकुमारनन्दस्य कृष्णकरनन्दस्य विनयकार्तिकनन्दस्य दीप्तिमणिनन्दस्य कियानन्दस्य रोहितानन्दस्य दहकुटुम्बानां पशुपतिनगरस्य सत्यनारायणनन्दस्य इन्द्रकलानन्दस्य नवीनकुमारनन्दस्य सवितानन्दस्य सहस्रनन्दस्य लक्ष्मीनन्दस्य यागरगोत्रस्य मोहननन्दस्य वारिनन्दस्य ऋषिकेशनन्दस्य सहकुटुम्बानां श्रीमल्भद्रस्य वेणुगोपालनन्दस्य उमादेवीनन्दस्य हर्षवर्धननन्दस्य हरिवर्धननन्दस्य सहकुटुम्बानां पशुपतिनगरस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौरजितनन्दस्य सुब्बारावनन्दस्य वेङ्कटरमणनन्दस्य सहकुटुम्बानां भारद्वाजभद्रस्य कनिरामनन्दस्य शेषनन्दस्य वेङ्कटश्रीकान्तनन्दस्य सहकुटुम्बानां कौलिकभद्रस्य अरेन्द्रगौडनन्दस्य अनितानन्दस्य ऋषिधरगौडनन्दस्य कृष्णगौडनन्दस्य जरितानन्दस्य आदित्यगौडनन्दस्य ऋतिकानन्दस्य विनयकुमारगौडनन्दस्य अवन्तिकानन्दस्य कुटुम्बानां कौलिकभद्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौडनन्दस्य श्राव्यानन्दः कुटुम्बानां कौलिकभद्रस्य नागभूषणगौडनन्दस्य गौरवनन्दस्य साईजयगौडनन्दस्य सङ्गीतानन्दः कुटुम्बानां जगदाभरणभद्रस्य वेङ्कटरमणमूर्तिनन्दस्य अरुणानन्दस्य फल्गुनन्दः कुटुम्बानां रामानुभद्रस्य नन्दीनन्दस्य श्रावणनन्दस्य श्रेयान्तैनन्दः कुटुम्बानां वर्षनमर्षभद्रस्य नागराजनन्दस्य श्रीलतानन्दस्य शिवकुमारनन्दस्य आकाङ्क्षानन्दः कुटुम्बानां रविप्रभद्रस्य चन्द्रमौळिनन्दस्य बकुलादेवीनन्दस्य पृथ्वीनन्दस्य सुष्मानन्दस्य निर्वीनन्दः कुटुम्बानां नागेशभद्रस्य चन्द्रस्वरूपपात्रनन्दस्य प्रभारिनन्दस्य प्रियानन्दः कुटुम्बानां चन्द्रगौडभद्रस्य ईश्वरानन्दस्य अत्यावधिनन्दस्य लोकेशानन्दस्य अनितानन्दस्य गुरुचरणनन्दस्य विहीनानन्दस्य किशोरनन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निकितानन्दस्य गान्धीनन्दस्य हेतुनन्दस्य निधीश्रीनन्दः कुटुम्बानां आत्रेयभद्रस्य चोळनारायणभद्रस्य अरुणाश्रीनन्दः कुटुम्बानां कौलिकभद्रस्य शङ्कराजनन्दस्य चेतनानन्दस्य प्रत्युत्नन्दस्य लक्ष्मीनन्दः कुटुम्बानां कौलिकभद्रस्य शिवशङ्करनन्दस्य जोषानन्दस्य साईशितानन्दस्य अभिनन्दः कुटुम्बानां गिरकरभद्रस्य वनकुमारनन्दस्य रत्नानन्दस्य चार्मिनन्दस्य कुटुम्बानां प्रतिष्ठमहर्षिभद्रस्य अरुणकुमारनन्दस्य प्रियांकानन्दस्य दीक्षितानन्दस्य जयरामानन्दस्य दक्षिणभागवद्रस्य सिद्धरामस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य पार्वतीनन्दस्य वीरनन्दस्य गौतमनन्दस्य कुटुम्बानां मार्कण्डेयवर्धस्य अक्षरानन्दस्य कुमारनन्दस्य संहितानन्दस्य चरितानन्दस्य सहकुटुम्बानां वार्जुनस्य साम्बशिवदीपट्टनन्दस्य शैलजानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवीनन्दः कुटुम्बानां वसिष्ठमहर्षिवर्धस्य साईदिनेशनन्दस्य श्रावणीनन्दस्य श्रीहानन्दस्य सहकुटुम्बानां मार्कण्डेयवर्धस्य राममोहनरावनन्दस्य रेणुकानन्दस्य साईप्रेक्षानन्दस्य प्रीतिनन्दः कुटुम्बानां चन्द्रवर्धस्य संतोषकुमारनन्दस्य रजितानन्दस्य वेङ्कटरमणनन्दः कुटुम्बानां गौरवपुत्रस्य पट्टाभिरामाचरणनन्दस्य माधवेनन्दः कुटुम्बानां गौरवपुत्रस्य रविचरणनन्दस्य
रविचन्द्रानन्दस्य राम अनिलानन्दस्य ब्रह्माणम् आतिरथगोत्रस्य एयमन्दिनन्दस्य लक्ष्मीविद्यानन्दस्य लक्ष्मीप्रत्यानन्दः ब्रह्माणम् देवराजगोत्रस्य रवीन्द्रनाथनन्दस्य सुभाषिनन्दस्य निहारिका रेड्डिनन्दस्य कार्तिका रेड्डिनन्दस्य रामसुब्बा रेड्डिनन्दस्य नागलक्ष्मणन्दः ब्रह्माणम् कश्यपरिश्वत्रस्य अनुजनन्दस्य अभिषेकान्तः ब्रह्माणं कश्यपरिश्वत्रस्य अरविन्दकुमारनन्दस्य उमानन्दस्य विद्युत्नन्दस्य मानसेनन्दः ब्रह्माणं मुत्यम्बेडगोत्रस्य सरोजिनीबाईनन्दस्य भाग्यनन्दस्य श्रीनिवासनन्दस्य कवितानन्दस्य सिद्धार्थनन्दस्य सहस्रानन्दः ब्रह्माणं ब्रह्मगोत्रस्य इंदिराबाईनन्दस्य मोहन शिवकुमारनन्दस्य श्रुतिनन्दस्य अभिषेकनन्दः ब्रह्माणं पुलिगोत्रस्य राजेन्द्रनन्दस्य निर्मलानन्दस्य यतीशनन्दस्य प्रणेशनन्दः ब्रह्माणं प्रसारगोत्रस्य अभिषेकनन्दस्य रेणुकानन्दस्य अदितिनन्दस्य रेयांशनन्दः ब्रह्माणं भारतगोत्रस्य अत्वशानन्दस्य उमानन्दस्य विनायकनन्दस्य सह ब्रह्माणं मार्कण्डेयगोत्रस्य श्रीकान्तनन्दस्य महेश्वरनन्दस्य अखिलनन्दस्य आरुष्यन्दः ब्रह्माणं सुरगोत्रस्य विश्वनाथ प्रताप यादवनन्दस्य अदनानन्दस्य श्रेयांश यादवनन्दस्य प्रतीक्षा यादवनन्दस्य दहकुटुम्बानां अश्विनीगोत्रस्य अशोककुमारनन्दस्य शारदानन्दस्य हरेशनन्दस्य विक्टोरियानन्दस्य दियानन्दस्य नित्यानन्दस्य दहकुटुम्बानां अनुरोधस्य बालकृष्णानन्दस्य मंजुलानन्दस्य वीरदानन्दस्य एयस्विनन्दस्य देवांशं दहकुटुम्बानां बडगरशोधस्य अत्यावधिदेवनन्दस्य हरिकुमारनन्दस्य श्रीगौरीनन्दस्य निष्कानन्दस्य अर्जुननन्दस्य पार्थसारथनन्दस्य अन्यस्पतिनन्दस्य श्रीरामनन्दस्य दहकुटुम्बानां तोगलपत्रस्य दयानन्दस्य वरलक्ष्मीनन्दस्य वाणेशनन्दनन्दस्य नागराजयादवनं दहकुटुम्बानां कुलमालगोत्रस्य रोशननन्दस्य इंदुनन्दस्य अखिलानन्दस्य निष्ठानन्दस्य दहकुटुम्बानां कन्याकुलगोत्रस्य साईकरणनन्दस्य प्रतिमानषण्मुखानन्दनं दहकुटुम्बानां भूधरगोत्रस्य नरसिंहानन्दस्य विजयलक्ष्मीनन्दस्य चन्द्रशेखरं लतानन्दः कुटुम्बानां कुशलगोत्रस्य गीतश्रीनन्दस्य राजनन्दस्य चन्द्रहासनीनन्दस्य पुनर्दमिनं दहकुटुम्बानां भारतगोत्रस्य रतन बालनन्दस्य संध्याराणीनन्दस्य ऐश्वर्यनन्दस्य अरिष्टानन्दस्य कार्तिकेयनन्दस्य कुटुम्बानां रतन बालनन्दस्य संध्याराणीनन्दस्य ऐश्वर्यनन्दस्य अरिष्टानन्दस्य कार्तिकेयनन्दस्य कुटुम्बानां गौरीगोत्रस्य जयरामगौडनन्दस्य राणीनन्दस्य अरुणकुमारनन्दस्य गीतानन्दस्य हर्षवर्धनन्दस्य कुटुम्बानां चन्द्रबालगोत्रस्य हरिप्रसाद रेड्डनन्दस्य ज्योतिनन्दस्य चितयेन्द्रप्रसाद रेड्डनन्दस्य विनीतप्रसाद रेड्डनन्दस्य सहकुटुम्बानां रुद्रगोत्रस्य जयकुमारनन्दस्य तादेवीनन्दस्य आदित्यनन्दस्य आर्यनं सहकुटुम्बानां गौरीगोत्रस्य कौण्डिन्यगोत्रस्य वासुदेवनन्दस्य काव्यानन्दस्य प्रणवीनन्दस्य यशस्विनन्दस्य सहकुटुम्बानां आरुष्यगोत्रस्य हनुमन्तरावनन्दस्य लक्ष्मीनन्दस्य पार्थानन्दस्य स्वातिनन्दस्य रुक्मिणीनन्दस्य आदित्यनन्दस्य सहकुटुम्बानां सनातनगोत्रस्य रघुचारिनन्दस्य लावण्यनन्दस्य दीपकनन्दस्य पवननन्दस्य चन्द्रशरणस्य सहकुटुम्बानां सनातनगोत्रस्य लोकश्रीनन्दस्य अरुणनन्दस्य वेन्नूरनन्दस्य देवम्मानन्दस्य सहकुटुम्बानां पुण्यगोत्रस्य कोटेश्वररावनन्दस्य केशवकुमारीनन्दस्य वेङ्कटसायिनन्दस्य अक्षतानन्दस्य सहकुटुम्बानां गल्लीगोत्रस्य संजयनन्दस्य रविनन्दस्य भास्करनन्दस्य सहकुटुम्बानां बालकगोत्रस्य सोमयनन्दस्य रूपादेवीनन्दस्य शरण्यनन्दस्य यतीशनन्दस्य यलीशानन्दस्य सहकुटुम्बानां शिवगोत्रस्य साईकरणनन्दस्य हेमलतानन्दस्य शैलजानन्दस्य पद्मानन्दस्य सहकुटुम्बानां मधुरपालगोत्रस्य सुधाकररेड्डनन्दस्य निरञ्जननन्दस्य अभिषेककृष्णनन्दस्य दिव्यानन्दस्य कलाबेबीनन्दस्य मयूखानन्दस्य सहकुटुम्बानां टङ्गुलगोत्रस्य अरुणकुमाररेड्डनन्दस्य पुष्पानन्दस्य अन्विहानन्दस्य मदनमोहनरेड्डनन्दस्य वलक्ष्मीदेवनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य धनचक्रगौडनन्दस्य राजेश्वरीनन्दस्य
हर्षवर्धनगौण्डम्यस्य सहकुटुम्बानां सनातनगोत्रस्य सिद्धार्थनम्यस्य प्रदर्शनम्यस्य शोभारण्यस्य सहकुटुम्बानां मोदुलगोत्रस्य रामगोपालरेड्डम्यस्य श्रावणिनम्यस्य गोवर्धनरेड्डम्यस्य विजयलक्ष्मणं सहकुटुम्बानां मार्कण्डेयगोत्रस्य वेणुगोपालनम्यस्य वाणेश्वरनम्यस्य विनीतनम्यस्य प्रत्युषणं सहकुटुम्बानां कुमारगोत्रस्य अश्वतरेड्डम्यस्य पद्मनाम्यस्य राजेशरेड्डम्यस्य अमृतनम्यस्य सहकुटुम्बानां बेलबालगोत्रस्य रविशङ्करनम्यस्य संजयनम्यस्य मामहेश्वरनम्यस्य विजयलक्ष्मणं सहकुटुम्बानां वसिष्ठगोत्रस्य विश्वनाथरवीन्द्रनम्यस्य निर्मलनम्यस्य अभिजितं सहकुटुम्बानां भारद्वाजगोत्रस्य मजनानम्यस्य निखिलानं सहकुटुम्बानां कल्पगोत्रस्य रमादेवीनम्यस्य मनोजानम्यस्य सूर्यरावनम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लंराक्षसमनन्यस्य मीनाक्षीदेवनम्यस्य वीरेश्वरनं सहकुटुम्बानां टङ्गोलगोत्रस्य सन्तोषरेड्डम्यस्य यशस्रेड्डम्यस्य हंसनीरेड्डम्यस्य रजतरेड्डं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासनगौण्डम्यस्य साईज्योतिनम्यस्य दीपांशगौण्डम्यस्य दक्षिणतनम्यस्य सावित्रीनं सहकुटुम्बानां मुनुगोलगोत्रस्य वीरप्रवीणरेड्डम्यस्य चैतन्यनम्यस्य आरुषनम्यस्य निर्वाणं सहकुटुम्बस्य रघुवंशस्य रणधीरकुमारनम्यस्य शलानम्यस्य सूर्यकुमारनम्यस्य कार्तिकेयनं सहकुटुम्बानां नागेन्द्रवासुदेवस्य दिलीपकुमारनम्यस्य मनीषानम्यस्य रेणुकानम्यस्य कीर्तनम्यस्य द्रोणम्यस्य गौतमकुमारनं सहकुटुम्बानां गौतमसूत्रस्य अनिकुमारनम्यस्य सौजन्यनम्यस्य वेङ्कटनागरदेशनम्यस्य सहकुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रनम्यस्य सुरेखानम्यस्य शिवरामकृष्णप्रसादनम्यस्य बालाजी प्रसादनम्यस्य कलावतीनम्यस्य सहकुटुम्बानां धनुर्यगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनम्यस्य वाणिनम्यस्य जन्मवर्मनम्यस्य लक्ष्मीशक्तिनम्यस्य यन्नम्यस्य ऋषीनं सहकुटुम्बानां श्रीगोत्रस्य श्रीवत्सलगोत्रस्य जगन्मोहनरावनम्यस्य पवननम्यस्य रैमानखनम्यस्य भारतीनम्यस्य सहकुटुम्बानां राजनगरगोत्रस्य श्रीकल्याणनम्यस्य सुधारानम्यस्य श्री वैष्णवनं सहकुटुम्बानां श्रीरामगोत्रस्य अश्विनटम्यस्य पावनटम्यस्य भीमटम्यस्य प्रियांशरणं सहकुटुम्बानां पीतलगोत्रस्य राकेशनम्यस्य सहकुटुम्बानां कोणालगोत्रस्य दुर्गाप्रसादनम्यस्य सुब्बालक्ष्मीनम्यस्य यशवन्तवेङ्कटसाईकुमारनम्यस्य श्यामिका गौरीप्रियनं सहकुटुम्बानां सुवर्णसोदरस्य अग्निमित्रनम्यस्य स्मृतिनम्यस्य आरुष्णम्यस्य ज्ञानेश्वरनम्यस्य रत्नमारणं सहकुटुम्बानां परिगोत्रस्य अनन्तकुमारनम्यस्य अपितनम्यस्य पुरान्तनम्यस्य प्रवर्तनं सहकुटुम्बानां परिगोत्रस्य अनन्तकुमारनम्यस्य अत्यपत्रनम्यस्य दीक्षणम्यस्य सुवंशिकनम्यस्य चन्द्रकरणम्यस्य सहकुटुम्बानां चरकुलगोत्रस्य मोहनरेड्डम्यस्य सीतानम्यस्य श्रीरामनेत्रम्यस्य नीलाक्षरनम्यस्य राधारेड्डम्यस्य सहकुटुम्बानां कमण्डलगोत्रस्य रङ्गैगौण्डम्यस्य मङ्गम्मनम्यस्य साईरामगौण्डम्यस्य तुलसीनम्यस्य सहकुटुम्बानां तुलसीटगोत्रस्य वेङ्कटगुरुशरणं कार्तिकनम्यस्य मध्यमानम्यस्य महालक्ष्मी साईकृतिनम्यस्य श्रीनिवासरावणम्यस्य सत्यवतीनं सहकुटुम्बानां काकवेणुगोत्रस्य राधेयनम्यस्य निर्मलनम्यस्य कृष्णनम्यस्य गङ्गामयिनम्यस्य श्रीकान्तनम्यस्य मुरळीनम्यस्य ज्योत्सवनम्यस्य सहकुटुम्बानां ज्योत्सवनम्यस्य सहकुटुम्बानां रचिकान्तगोत्रस्य